हरि ओम। रामो राजमणिः सदा विजयते, रामं रमेशं भजे। रामेणाभियता निशाचरचमू, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे, हे राम मां पालय, हे राम मां पालय। शुभं भवतु कल्याणं। प्रियांशः छात्रः व्याकरण विभागे अध्ययनरताः शास्त्री प्रथम वर्षीय छात्राणां कृते अद्याहं कारक प्रकरणम् अधिकृत्य कर्तुरीत्वं कर्म इति सूत्रम् आश्रित्य साम्प्रतं पाठयामि। सावधान भूत्वा सर्वे छात्राः मनोयोगेन श्रूयन्ताम्। सूत्रम् अस्ति कर्तुरी इप्सिततमं कर्म। सूत्रस्यार्थः आप्नोतेः शनन्त्वात् मतिबुद्धिः पूजार्थेभ्यः इति क्तप्रत्यये। इप्सिततमम् इति अतिशयेन इप्सितम् इति इप्सितम्, कृतस्य च वर्तमाने इति षष्ठे, कर्ता च अत्र चिकीर्षित। कर्मसंज्ञा वाक्योपात धातु वाच्य प्रधानी भूत व्यापाराश्रय रूप स्वतंत्र व्यापारः। स च केन आप्तुमिच्छति इति आकांक्षाया विशेषणीभूतेन व्यापारेण इति। अतएव मूले कर्तुः क्रिया आप्तुं कारकं कर्मसंज्ञं स्यात्। कर्तुः सूत्रस्य कर्तुः किम् अस्मिन् विषये विवेचयामि। ननु तदभावे केन आप्तुमिति उत्थिता आकांक्षायां कारकाधिकारेण व्यापारस्य लाभः। तेन च कर्तुः आक्षेपात् कर्तृवृत्ति व्यापार फलत्व प्रकारिके इच्छा निरूपित विषयताश्रयः। कर्म इत्यर्थे देवदत्तः ओदनं पच्यते इत्यत्र देवदत्त कर्तृवृत्ति व्यापारः फुत्कारत्वात् संतापनत्वरूपः तत्प्रयोज्यं फलं विक्लीति रूपम्। तादृश्य फलत्व प्रकारिच्छया मदवृत्ति व्यापार प्रयोज फलाश्रयः ओदनो भवतीति कारिका। तादृश इच्छा निरूपित विषयता ओदन निष्ठा। तादृश विषयता आश्रय ओदनस्य कर्मत्वे सिद्धे कर्तु ग्रहणं किमर्थम् इति चेत् न इति प्रश्नः। प्रकृत धातु व्यापाराश्रय कर्तृग्रहणाय कर्तुः पदस्य आवश्यकत्वात्। अन्यथा मासेषु प्रसक्तम् अश्वं मास नाशौ मा भूत् इति अन्यत्र बध्नाति इत्यर्थके। मासेषु अश्वं बध्नाति इत्यत्र मास भक्षण कर्तुः अश्वस्य मदवृत्ति व्यापार प्रयोज्य गलविलाध संयोग रूप फलाश्रयाः मासाः भवन्ति इति इच्छाया सत्त्वाधिकरण संज्ञां पादित्वा मासानां कर्मत्वापत्तेः। प्रकृत धातु व्यापाराश्रय कर्तुग्रहणेः तु नोक्त दोषः। अश्वस्य प्रकृति धातु उपात व्यापाराश्रयत्व अभावेन अग्रहणात्।
पुनः तमंगर्हणम किमर्थम अवयव द्वारा समुदाये प्रश्नः कर्तुम उद्देश्यम कर्मत्येव सिद्धे सूत्रे ईप्सितं ग्रहणं किमर्थमिति चेन्न ईप्सितं ग्रहणाभावे यत् किंचित् प्रकारक इच्छा उद्देश्यस्य कर्मत्वं दुर्भारम् यदा कृतभोजनः कश्चित् पयः पयोलाभलोभेन पुनर्ओदन भोजने प्रवर्तते तदा क्रिया उद्देश्यस्यापि पयसः कर्मत्व आपत्तेः क्रियते ईप्सित ग्रहणे फलाश्रयत्व प्रकारक इच्छा उद्देश्यस्यैव कर्मत्वेन न दोषः यत्र च फलाश्रयत्वेन उद्देश्यता पयोनिष्ठा तत्र पयः पिबति इत्यादो भवत्येव ईप्सितमत्वञ्च प्रकृतधात्वर्थ प्रधाने भूत व्यापार प्रयोज्य प्रकृतधात्वर्थ फलाश्रयत्वेन उद्देश्यत्वरूप इति एतेन अग्निर्माणवकं द्वारयति इत्यादो न दोषः वारणानाम् ईप्सितः इत्यस्य उद्देश्यता अग्नो ईप्सितत्वात् तत्र पंचमी माणवकस्य च ईप्सितं मत्तत्वादनेन कर्मत्वं च द्वितीयेति दिक् भवति तत्र पुनः सूत्रे अस्ति कर्म ग्रहणं किम कर्तुः आप्तुं कर्म ग्रहणं किमर्थम् अधिसिंहस्थासां कर्म इत्यतः कर्मानुवृत्ति संभवे सूत्रे कर्म ग्रहणं व्यर्थमिति न आधार निवृत्त्यर्थ मात्र कर्म ग्रहणम् एकयोग निर्दिष्टानां सहैव इति परिभाषा जागरूकत्वात् आधार पद विहितापि अनुवृत्तं स्यात् तेन गेहं प्रविशति इत्यत्रैव कर्म संज्ञा स्यात् हरिं भजति इत्यादो न स्यात् इति क उदाहरण रूपेण हरिं भजति हरिशब्दस्य कर्तृत्वं कर्म इत्यनेन भजकर्तृ वृत्ति क्रिया जन्य प्रीति रूप फलाश्रयत्वेन उद्देश्यतया कर्म संज्ञायां कर्मणि द्वितीयायाः इति द्वितीया द्वयेकयोः द्विवचने एकवचने एकवाक्यतयाः द्वितीयकवचनेऽपि अमी पूर्वः इति पूर्वरूपेः मनुस्वार इति अनुस्वारे हरिं भजति इति सिद्धम् अन्यतोदाहरणं हरिशब्दते हरि अत्र हरिशब्दस्य कर्तृवृत्ति सेवा रूप प्रक्रिया जन्य प्रीति रूप फलाश्रयत्वेन उद्देश्यतया कर्तुः इष्टं कर्म इति कर्मत्वेपि शब्दते इति अस्य कर्मतिङ् अभिहितत्वेन द्वितीया अनभिहिते इत्यधिकार विहितत्वेन अप्रत्यया हरित्व हरिपुंसत्वरूपाणां नियमेन उपस्थितया प्रातिपदिकार्थ इति सूत्रेण प्रातिपदिकार्थ लिंग परिमाणवचन इति सूत्रेण प्रातिपदिकार्थमात्रे प्रथमः हरिः शब्दते इति साधुः विषम वृक्षोऽपि संवृद्ध्य उदाहरणमस्ति अत्र विष वृक्षस्य संवर्धन क्रिया निरूपिता कर्मत्वेपि अमिना निपातेन एतत् कर्मत्व अस्य अभिधान तत्र कर्मणि न द्वितीया न भीते इति अधिकार विहितेन किन्तु प्रातिपदिकार्थमात्रे प्रथमेव विषम वृक्षोऽपि संवृद्ध्य स्वयं छेतुम् असाम्प्रथम् इति ग्रामम् अन्यतुदाहरणम् ग्रामं गच्छन् तृणमस्पृशते उत्तरदेश संयोगानुकूल व्यापारो गमधात्वर्थ तद व्यापार प्रयोज्य फलाश्रयत्वेन ग्रामस्य कर्तृत्वं कर्म इत्यनेन कर्मत्व स्पृश्य मानतृणस्य इप्सिततमम्
स्वभावेपि गंगा स्पृशति इत्यादो स्पृश्य मानस्य ईप्सितमस्य गंगा इव क्रियाजन्य संयोगात्म फलश्रायत्वेन तथा युक्तं च अनिप्सितम् इति सूत्रेण कर्मत्वं कर्मणि द्वितीया इति अनेन उभयोरपि हि द्वितीया द्वैकवचने एकवचने इति अनेन एकत्व विवक्षायां द्वितीय एकवचनेपि अमि पूर्वम् अति हि पूर्वरूपे ग्रामं गच्छन् तृणं स्मृति इति सिद्धम्। ओदनं भुञ्जानो विषं भुङ्क्ते मुखे प्रक्षिप्तस्य गल विवर प्रवेशानुकूलो हनु जलानादि व्यापारो अर्थ भुञ्ज धातो तद व्यापार प्रयोज गल विलाध संयोग रूप फलाश्रयत्वेन वज्यमान ओदनस्य इप्सितमत्वाच्च कर्तृत्वं कर्म इत्यनेन कर्मत्वं विषयस्य द्विषतया इष्टत्वम् इप्सिततमम् आत्मभावेपि ओदनादेव इव क्रियाजन्यफल विवर प्रवेशात्मकाश्रयत्वेन तथा युक्तं च अनिप्सितम् इत्यनेन कर्मत्वं कर्म इति उभयोपरि द्वितीया एकत्व विवक्षायां द्वयको द्विवचने एकवचनेति द्वितीयेक वचने अमि पूर्ववः इति पूर्वरूपे ओदनं भुञ्जानो विषं भुङ्क्ते इति। अग्रे दिने अकथयन्ति सूत्रे पुनः विचारं करिष्यामि पाठिष्यामि इत्येव कस्मात्